गुरुरात्मा दुरारि है गुरुर्गुरुतमो धाम सत्य सत्य पराक्रम है निमिडो निमिडस्त्रग्वे वाटस्पतिरुतारधीः अग्रणीः ग्रामणे श्रीमान् न्यायो नेता समीरण है सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा संवृत संप्रवर्धन है अहस्संवर्त गोवर्णिर्णिलो धरणीधर है सुप्रसाद प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः सत्कर्ता सत्कृतसाधुर्जन्हरनारायणो नर है असंख्येजो प्रमेजात्मा विशिष्टशिष्टकृच्छिः सिद्धार्थ सिद्धसंकल्प सिद्धिद सिद्धिसाधन है वृणाहि वृणभो विष्णुर्वृषपर्वा वृषोदर है वर्धनो वर्धवानश्च विविक्तश्रुतराकर है सुभजोदर्धरो वाग्मे महेन्द्रो वसदो वसः नैकरूपो बृहद्रूपस्य विष्टः प्रकाजन है तोजस्तेजोद्युतधरः प्रकाशात्मा प्रतापर है रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानस्य च बिन्दुश्वरेश्वरः औषधञ्जगतस्येतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिगुर्जिगावर्तो नैकमाजो महाजनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्टशिखण्डेन हुडो वृणः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपाम्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजदेवः पुरन्दरः अडोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलस्य दावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भशरीरभृतो महर्धृडद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतलशरभो भीमः समयज्ञो हविर्हविः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुरदामोदरः सहः महीधरो महाभागो वेगवानमिताजनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टा तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेजो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वाजिरथोक्षितः ऋतस्तुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्यजो अर्थोऽनर्थो महाकोटो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समेहनः यज्ञयुज्यो वहेजश्च कृतशत्रुसुधाङ्गतिः सर्वदृढेऽपि मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतस्सुमुखसूक्ष्मस्सुकोटस्सुकृतस्सुहृदो मनोहरो चितक्रोधो वीरबाहुर्विदारणः स्वापनस्वमिडो व्यापे नैकात्मानैककर्मकृतो वत्सलो वत्सलो वत्सेरत्नगर्भो धनेश्वरः धर्मकृद्धर्मकृद्धर्मे सदसत्क्षरमक्षरो अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तरेम सत्त्वस्तजिह्मो भूतमहेश्वरः आदिदेवो महादेवो देवेणो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपो मृतमस्सोमः पुरुडित्पुरुषत्तमः विनयो जयस्सत्यसन्धो दार्शार्हः सात्वदाम्पतिः जीवो विनयदा साक्षी मुकुन्दोमितविक्रमः अम्भोनिधिर्नन्दात्मा महोदधुटयोऽन्तकः अजो महानस्वाभाव्यो जतामित्रः प्रमोदनः आनन्दोनन्दनोनन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिल आचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रतडाध्यक्षो महादृङ्गः कृतान्तकृतो महावराहो गोविन्दस्तुडेणः कनकाङ्गदी गुह्यो कभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोचितः कृष्णो धृतः सङ्कर्टनोत्सुतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमालीहलाजितः आदित्योद्योतरादित्य सहिष्ठुर्गतसत्तमः सधन्वाखण्डवरठुर्दारुणो द्रविणप्रदः देवस्मुक्सर्वदृग्व्यासो वाचस्पतरयो निजः त्रसामासामकस्सामनिर्वाणं भेटको सन्न्यासिकृच्छमस्यान्दो निष्ठाढान्दिः पराजिणं शुभाङ्गस्यान्दिदस्रष्टा कुमुदः कुमलेटयः गोहितो गोपधरगोप्ता वृषभाक्षो वृषप्रियः अनिवर्तेन वृत्तात्मा संक्षेप्ताक्षेमकृत्सिमः श्रीवत्समक्षा श्रीवास